गुंसि जगिरे तस्मात् तस्माजाताय जावयः रमजग्नं बर्हिः प्रोक्षं पुरकं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयजत पुरकं व्यवदधुः कथिता विकल्पयन्नामुखं किम् अस्यासीत् किं बाहो किमोरोपादा उक्त्येते। ब्राह्मणोऽशमुखमासीत् बाहुराजन्यः कृतः ऊरो तदिशापतिव्यागुंशोद्रो अजायते चन्द्रमा मनसो जातकचोः सूर्यो अजायते सोऽत्राद्वायुष प्राणशमुखादग्निरजायते। ॐ नाभ्यायासीदन्तरिक्षगुं शेष्णो द्यौः समवर्ततापदभ्यां भूमिदिशः शूद्रान् तथा लोकान् कल्पयन्ना। हरिः ॐ यत्पुरुषेण हविखा देवाजिग्मतन्वतो वसन्तोषासीदाजं ग्रीष्मजमहासरदभिः सप्तस्यासनि परिधर्ति सप्तसमिता कृताः देवाजिग्मतन्वायोधं पुरकं वशुं मा। ॐ।